अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। सर्वादौ नववर्षस्य भूरिशः शुभकामनाः भवद्भ्यः सर्वेभ्यः अपि। प्रारभन्ते प्रमुखवार्ताः। देशे दृश्यते नववर्षस्य महान् उत्साहः। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च प्रदत्तवन्तः नववर्षस्य शुभकामनाः। जगति अनेके देशाः नववर्षस्य भव्यं स्वागतं कृतवन्तः। ऑकलैंडतः पेरिस नगरं यावत् भव्य समारोह पुरस्सरं सञ्जातं नूतनवर्षस्य भव्यं स्वागतम्। अधिदेशम् अद्य प्रभृति प्रवर्तन्ते अनेके नवाः नियमाः। वस्तु सेवा कर नियमे, बैंकाधिलेखादिषु नियमेषु अपि अद्य प्रभृति एव भवति परिवर्तनम्। देशे अद्य प्रभृति समारभते वन नेशन वन सब्स्क्रिप्शन इति योजनायाः प्रथमं चरणम्। छात्राः, शिक्षकाः, शोधकर्तारः च प्राप्स्यन्ति एकस्मिन्नेव मञ्चे सहस्राधिकं शोधलेखाधिकम्। अपि च नववर्षे उत्तरभारते शीतप्रकोपः। आगामिनं दिनद्वयं यावत् पर्वतेषु अवलोकयिष्यन्ते हिमपातः। तावत् अनेकेषु क्षेत्रेषु तापमाने परिवर्तनकारणेन शीतप्रवर्धनम्। आङ्ग्लनववर्षस्य पुनरपि भवद्भ्यः सर्वेभ्यः अपि भूरिशः शुभकामनाः। आरभन्ते प्रमुखाः वार्ताः विस्तरेण। देशे अद्य नववर्षस्य सोत्साहं भव्यं च शुभारम्भं सञ्जातम्। कश्मीरतः कन्याकुमारीं यावत् जनाः नववर्षस्य उत्साहे दृष्टिं गताः। तावत् गोवानगरे अपि नववर्षस्य शुभं स्वागतं समाचरितम्। तत्र हि प्रसिद्धे गोवानगरे अथ मुम्बै महानगरस्य मरीन् ड्रैव् इत्यत्र पर्यटकाः गतवर्षस्य समापनम् अथ नववर्षस्य स्वागतं महता उल्लासेन कृतवन्तः। भोपालनगरे अपि नववर्षस्य उत्साहः नयनगोचरी अभवत्। जनाः तत्र नृत्यगानपूर्वकं नववर्षस्य स्वागतं कृतवन्तः। पंजाब प्रान्तस्य अमृतसर स्थले अपि नववर्षारम्भे जनेषु महान् उत्साहः दृष्टिं गतः। नववर्षस्य स्वागतं तत्र जनाः स्वर्णमन्दिरे नमनपुरस्सरं समाचरितवन्तः। तत्र हि नववर्षस्य स्वागतार्थं प्रभूतसंख्यायां जनाः स्वर्णमन्दिरे एकत्रिताः अभवन्। राष्ट्रपतिपदासीना द्रौपदी मुर्मु देशस्य नागरिकेभ्यः आङ्ग्लनववर्षस्य शुभकामनाः दत्तवती। सर्वेभ्यश्च अस्माकं समाजं, राष्ट्रं च एकतायाः, उत्कृष्टतायाः च मार्गे अग्रे नेतुम् आग्रहं कृतवती। सा सन्देशे कथितवती यत् नववर्षस्य आगमनं नवीनां स्वप्नानाम्, आकाङ्क्षाणां च आरम्भस्य प्रतीकभूतम् अस्ति। राष्ट्रपतिना उक्तं यत् अयम् अवसरः अस्माकम् इच्छापूरणाय, नवोत्साहेन अग्रे वर्धनाय अवसरं ददाति। आगम्यताम्, वयं नववर्षस्य स्वागतं प्रसन्नतया, उत्साहेन च कुर्मः। तावत् उपराष्ट्रपतिः जगदीप धनखड़ वर्यः अपि देशस्य समस्त नागरिकेभ्यः आङ्ग्लनववर्षस्य शुभकामनाः प्रदत्तवान्। सः राष्ट्रस्य यात्रायाम् एतत् क्षणं महत्त्वं विज्ञाय एतद् वर्षम् अस्मद् गणतन्त्रयात्रायाः महत्त्वपूर्णमिति कथितवान्। स्वसन्देशे उपराष्ट्रपतिः राष्ट्रस्य संविधाननिर्मातृभिः निर्धारितदृष्टिकोणं प्रति स्वात्मानं पुनः समर्पणाय आग्रहं कृतवान्। असौ 47-उत्तर-2000 यावत् विकसितभारतस्य लक्ष्यप्राप्तेः दिशि निरन्तरं प्रगतिपथि वर्धनाय बलं प्रदत्तवान्। प्रधानमंत्री नरेंद्र मोदी आत्मविश्वासेन संभरितस्य भारतस्य परिदृश्यं दर्शयन् सामाजिके सञ्जालपटले एकं दृश्याङ्कनं प्रकाशितवान्। अथ देशवासिभ्यः नववर्षस्य शुभकामनाः प्रदत्तवान्। अत्रान्तरे प्रधानमंत्री नरेंद्र मोदी गतवर्षावधौ प्राप्तम् उल्लेखनीय प्रगति परिवर्तनादिकं च स्मृतवान्।
प्रधानमंत्री मोदी उक्तवान् यत् वयं 25 वर्षावधौ इतोपि अधिकं श्रमं कर्तुम् अथ विकसितभारतस्य स्वप्नं साक्षात्कर्तुं दृढसङ्कल्पिताः स्मः। नववर्षस्य अवसरे उज्जैन स्थितस्य भगवतः महाकालस्य आशीर्वादाभिलाषिणः श्रद्धालवः प्रातःकालादेव भगवान् महाकालमन्दिरं प्राप्नुवन्ति। श्रद्धालुसम्मर्दं वीक्ष्य महाकालेश्वरमन्दिरप्रबन्धसमित्या जनपदप्रशासनेन सह आरक्षिभिः अपि सुरक्षायाः व्यापकव्यवस्था विहिता अस्ति। प्रधानमंत्री नरेंद्र मोदी फ्रांस देशस्य संस्कृतविदः डॉक्टर पियरे सिल्वेन् फिलियोज़ैट् इत्येतस्य निधने दुःखं व्यक्तवान्। सः एक्स इत्याख्ये सामाजिकपटले लिखितवान् यत् डॉक्टर पियरे सिल्वेन् फिलियोज़ैट् इत्यसौ संस्कृताध्ययनं विशेषतः साहित्यव्याकरणक्षेत्रे लोकप्रियं कर्तुं स्वानुकरणीयप्रयत्नेभ्यः स्मरेत्। सः भारतेन भारतीयसंस्कृत्या च गभीरतया सम्बद्धः जातः आसीत्। तस्य निधने दुःखम् अभवत्। दुःखस्य अस्मिन् काले मम संवेदनाः तस्य परिवारेण मित्रैः च सह सन्ति। भाजपादलस्य नेत्री बांसुरी स्वराजः अरविन्द केजरीवालं विरुध्य सबलम् उक्तवती यत् अरविन्द केजरीवालः निर्वाचनस्य वाक्यानि छलपूर्णं व्यवहारं नीत्वा जनानां पार्श्वं गच्छति। एतस्य प्रशासनेन 17 मासेभ्यः इमाम् इत्येतेभ्यः वेतनं न दत्तम्। अधुना अरविन्द केजरीवालः तुष्टीकरणस्य राजनीतिं करोति। केजरीवाल जी है कि वो आम आदमी पार्टी की सरकार है जिसने 17 महीनों से ना इमामों को वेतन दिया, ना मौलवियों को वेतन दिया। और जब वो पहुंचे उनके घर पर प्रदर्शन करने के लिए तो उस समस्या का निदान करने की चेष्टा नहीं करी। ये तुष्टीकरण की राजनीति है जहां पर उन्होंने कह दिया कि वो पुजारियों को और ग्रंथियों को वेतन देंगे। मैं पूछना चाहती हूं कि जब मौलवी आपके यहां पर पहुंचे थे तब तो इन्होंने जवाब में ये कह दिया था कि भाई ये वेतन नहीं है, ऑनरेरियम है। ऑनरेरियम है, इसलिए अगर मेरे पास पैसा होगा तभी तो मैं दूंगा। तो मैं पूछना चाहती हूं कि केजरीवाल जी सरकार आपकी है, आजकल तो कोई भी मॉडल कोड ऑफ कॉन्डक्ट नहीं लगा, तो आप चुनाव की प्रतीक्षा क्यों कर रहे हैं? देहली कांग्रेस दलस्य नेता भूतपूर्व सांसदः संदीप दीक्षितः आपदलं विरुध्य सम्यक्तया आलोचनां कृतवान्। सः तस्य शिक्षा स्वास्थ्य प्रदूषण प्रकरणेषु अपि आलोचनां कृतवान्। संदीप दीक्षितः उक्तवान् यत् जनसंख्यावर्धनेन 12म्यां नामाङ्कने न्यूनता आगता अस्ति, यद्धि आपदलस्य देहल्याम् असाफल्यम् अस्ति। जितने बच्चे शीला जी के समय 11वीं 12वीं का इम्तिहान देते थे उससे कम बच्चे आज दे रहे। मैं ये पूछना चाहता हूँ, आबादी बढ़ गई है, करीबन 1 करोड़ 60 लाख से लेके आज 2 करोड़ 10 लाख मानी जाती है। कम से कम 25-30-50% बच्चे तो बढ़ने चाहिए थे ना। ये कौन सा आंकड़ा मुझे समझ में नहीं आ रहा। इसका मतलब है अगर बच्चे आ रहे हैं तो बच्चे जा भी रहे हैं। इन्होंने एक और आंकड़ा दिया कि दिल्ली में कोई भी डिस्पेंसरी काम नहीं कर रही थी, इसलिए हमने आम आदमी मोहल्ला क्लिनिक बनाए। कम से कम 560 जो है डिस्पेंसरियां उस समय दिल्ली में चल रही थी। इन्होंने क्या किया, 560 डिस्पेंसरी में से अधिकांश को बंद करके और मोहल्ला क्लिनिक खोली। बेटा ये था नई स्कीम लाके ना। देशे अद्य प्रभृति वन नेशन वन सब्स्क्रिप्शन इति योजनायाः प्रथमं चरणं समारभते। छात्राः, शिक्षकाः, शोधकर्तारः च प्राप्स्यन्ति एकस्मिन्नेव मञ्चे एतेन माध्यमेन सहस्राधिकं शोधलेखाधिकम् इत्यवधेयम्। तावत् अधिदेशम् अद्य प्रभृति एव प्रवर्तन्ते अनेके नवाः नियमाः। वस्तुसेवाकरनियमे बैंकादिलेखादिषु नियमेषु अपि अद्य प्रभृति एव भवति परिवर्तनम्। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः गतदिने प्रयागराजस्थलं सम्प्राप्य तत्र महाकुम्भायोजनार्थं जायमानाः सज्जताः निरीक्षितवान्। अत्रान्तरे योगी आदित्यनाथः अरैल स्थलं नगरनिगमस्य
बायो एनर्जी प्लांट इत्येतं संयुतितन्त्रं लोकार्पितवान्। 12.49 एकड़ परिमिते व्यापृते एतेन संयुतितन्त्रेण प्रतिदिनं 9,200 टन् मितं जैविक खाद्योत्पादनं भविष्यति। ततः अनन्तरं मुख्यमंत्री प्रयागराज स्थले संगम घाट इत्यत्र आरतीं कृतवान्। सममेव मुख्यमंत्री योगी आदित्यनाथः तत्र संगम ऐरावत संगमनोज्ज घट्टयोः अथ गंगा सेतोः समानान्तरं निर्मितस्य सेतोः निरीक्षणमपि कृतवान्। ततः परं मुख्यमंत्री योगी आदित्यनाथः तत्रैव भगवतः हनुमतः मन्दिरे दर्शनं पूजनं च विहितवान्। असौ मेला प्राधिकरणस्य सभागारे अधिकारिभिः सह समीक्षोपवेशनमपि कृतवान्। प्रयागराज स्थले ऐषमः महाकुम्भस्य भव्य दिव्यायोजनं भविष्यति। एतन्निध्याय प्रयागराज स्थलस्य पावनधरायां देशविदेशेभ्यः साधु सन्तानाम् आगमनं समारब्धमेव। तावत् उत्तरप्रदेश प्रशासनेन अपि 44 वर्षाणाम् अनन्तरम् आयोज्यमानाय महाकुम्भाय विशेषसज्जताः क्रियन्ते। शीतकालस्य प्रभावः समस्ते अपि उत्तरवर्ति भारते दृश्यते, यत्कारणेन सामान्यं जनजीवनम् अति प्रभावितमस्ति। एतस्मादेव शीतपवनतरङ्गस्य सञ्चेतना प्रवर्तिता अस्ति। पर्वतेषु प्रसृत हिमेन क्षेत्रेषु अपि तापमानम् अधोगतम् अस्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।